ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्योणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिषु प्रथमं पादं पठन्तः स्मः। पादस्यास्य क्षन्तव्यः उणादिषु द्वितीयं पादं पठन्तः स्मः। द्वितीयस्य अस्य पादस्य तृतीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं बहुलमन्यत्रापि संज्ञात् छन्दसोः इति। तत्र संज्ञाविषयात् वेदविषयाच्च अन्यत्रापि तत्र धातोः विहितस्यणेः लुक् भवति इति सूत्रस्य अर्थः दृष्टः। तत्र संज्ञापरकम् उदाहरणं छान्दसञ्च उदाहरणं व्याख्यात्रा प्रस्तुतमेव। मूले तु श्लोकपरतया उदाहरणानि उक्तानि। वान्तिपर्णशुषः वाताः ततः पर्णं मुचोपरे ततः पर्णरुहो वान्ति ततो देवः प्रवर्षति। तत्र पर्णशुषः पर्णमुचः पर्णरुहः इत्यादिषु प्रयोगेषु सर्वत्रापि अस्माभिः तत्र अणेर्लुग् व्यवस्था दृष्टा। ततः परं जोरी च इति सूत्रं पठितम्। अत्र जु इति धातोः रक् इति प्रत्ययः भवति, ईकारान्तादेशश्च भवति इति सूत्रस्य अर्थः दृष्टः। तत्र उदाहरणं तु जीरः इति साधितं। जश्चेत्येके ज्यावयोहानो इत्यस्मादपि सिद्ध्यति इदम् इति केचन वदन्ति इति तत्र उक्तं। ततः सुसूधागृधिभ्यः क्रन् इति क्रन् प्रत्ययविधायकं सूत्रं पठितं। सु इत्यादिभ्यः धातुभ्यः क्रन् इति भवति। सुरः सूरः धीरः गृध्रः इत्यादीनि उदाहरणानि तत्र साधितानि। ततः शुसिचि मीनान् दीर्घश्च इति अग्रिमं सूत्रं पठितं। शु इत्यादिभ्यः धातुभ्यः क्रन् इति प्रत्ययः भवति, अपि च धातूनां दीर्घोऽपि भवति। अतः शूरः सीरं चीरं मीरः इत्यादीनि उदाहरणानि दृष्टानि। तेषाम् अर्थचिन्तनम् अपि अस्माभिः कृतम्। ततः वाविन्धेः इति अग्रिमं सूत्रम् अस्माभिः पठितम्। वि इति उपपदे सति इन्धधातोः क्रन् इति प्रत्ययः भवति। तत्र न लोपः जातः, ततश्च रूपं साधितमस्माभिः। वीध्रं विमलं दीर्घोऽपि अत्र भवति। नैव सवर्णदीर्घे सति वि इति लभ्यते, एवमेव। ततश्च वृधिवपिभ्यां रन् इति सूत्रं पठितम्। आभ्यां धातुभ्यां रन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। वर्ध्रं चर्म प्राकारः इति उदाहरणद्वयं दृष्टं। ततः ऋज्रेन्द्राग्रवज्रविप्रकुब्रचुब्रक्षुरखुरभद्रोग्रभेरभेरशुक्रशुक्लगौरवन्रे रामालाः इति एतेन सूत्रेण ऋज्रादयः शब्दाः निपातिताः। तत्र 19 इमे भवन्ति। ऋज्रः नायकः, इन्द्रः अग्रं, विप्रः कुब्रः चुब्रः क्षुरः खुरः भद्रः भद्रं, उग्रः भेरः भेलः शुक्रः शुक्लः गौरः वन्रः इरा माला। एते शब्दाः अत्र अस्माभिः
अत्र रन्नन्ताः निपातिताः। तेषाम् अर्थविचारः अपि कृतः। कस्मिन् शब्दे कस्मिंश्चित् शब्दे तत्र मध्ये मध्ये क्वचित् विशेषः निपातनवशात् विधिः अपि दृष्टः, यथा क्वचित् दीर्घः इत्यादिकं। ततः समिकस उकन् इति अग्रिमं सूत्रं पठितम्। संयुपपदे कसधातोः उकन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र सम्यक् कसन्ति पलायन्ते जनाः अस्मादिति सङ्कसुकः इति उदाहरणं पठितं। दुर्जनः अस्थिरो वा इति अर्थः तत्र भवति। ततः पचिन्नशोरुणुकन् कनुममुच इति। तत्र पच अपि च नुम् आभ्यां धातुभ्यां पच अपि च नश् आभ्यां धातुभ्यां तत्र परतः नुकन् इति प्रत्ययः भवति। अपि च धातोः अनयोः यथासङ्ख्यं ककारान्तादेशः नुमागमश्च भवति। सूत्रस्य अर्थः पठितः। पाकुकः, सूपकारः, नंशुकः इति च नाशशीलादिषु अर्थेषु उदाहरणान्तरमपि दृष्टं। नंशुक इति अस्तु। ततः भियः कृकन् इति पठितं। भीधातोः कृकन् इति प्रत्ययः भवति। भीरुकः इति रूपं साधितं। ततः कुन् शिल्पिसंज्ञयोरपूर्वस्यापि इति तत्र सूत्रं पठितं। तत्र कस्मिंश्चित् उपपदे सति अपि च तत्र उपपदे असत्यपि उपपदं यदि नापि भवति तदा कस्माच्चित् धातोः कुन् इति प्रत्ययः भवति शिल्पिन्यर्थे संज्ञायां च गम्यमाने। अतः तत्र रजकः, इक्षुकुट्टकः, चरकः इत्यादीनि उदाहरणानि साधितानि। ततः चषकः, शुनकः, भषकः इति उदाहरणान्तराणि अपि तत्र दृष्टानि। तत्र पुनः कित्वात् उपधागुणाद्यभावः प्रयोजनम् अस्माभिः तत्र उदाहरणे दृष्टमेव। ततः रमेरश्चलो वा इति सूत्रं पठितं। रमधातोः कुन् प्रत्ययः भवति। रेफस्य च लत्वं भवति। तत्र रमको विलासी लमकः विकल्पेन नाम लत्वपक्षे लमकः इति। ततः जहातेर्द्वे च इति नाम ओहाक्त्यागे इति धातोः कुन् इति प्रत्ययः भवति। धातोः द्वित्वमपि भवति। द्वित्वे सति पूर्वस्य अभ्यासादीनि कार्याणि भवन्ति इति। जहकः त्यागी कालश्च इति नाम त्यागी इत्यर्थः कालः इत्यपि अर्थः जहकः इत्येतस्य भवति इति एतदर्थद्वयम् उदाहरणस्य दृष्टम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। चरक इति पातकोद्योगचरकतमालामलकानडः इत्यमरः। चषक इति चषको स्त्रीपानपात्रं सरकोऽप्यनुतर्षणम् इत्यमरः। शुनक इति शुनगतौ इत्यस्मात् कुनि रूपं। भषक इति भषभर्त्सन इत्यस्मात् रूपं। शुनको भषकः श्वास्यादलर्कस्तु सः रोगितः इत्यमरः। रमेरश्चलो वा रमौ क्रीडायामित्यस्मात् कुन् प्रत्ययः धातोरेफस्य लकारश्च वेत्यर्थः। लमक इति रूपं। जहातेर्द्वे च ओहाक्त्यागे अस्मात् कुन् स्यात् धातोर्द्वित्वं च स्यादित्यर्थः। जहातेर्द्वे ओहाक्त्यागे अस्मात् कुन् स्यात् धातोर्द्वित्वं च स्यादित्यर्थः।
जहक इति रूपम् इति एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। वयम् अस्माकं क्रमे उणादिषु द्वितीयस्य पाठस्य तत्र क्षन्तव्यं द्वितीयस्य पादस्य तृतीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे उणादिषु द्वितीयस्य पादस्य चतुर्थः पाठः आरब्धः भवति। तत्र अधुना अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। आम्, अग्रे सूत्रं भवति मूले व्याख्यायाञ्च धम च। तत्र धमः इति प्रथमं यत् पदं तत् पञ्चम्यन्तं भवति धमा इत्येतस्य, एवं खलु। अपि च धमः धम इति लुप्तप्रथमाकं भवति, विधीयमानं प्रथमान्तं च इति अव्ययं भवति। कुञ्शिल्पिसंज्ञयोरपूर्वस्यापि इत्यतस्मात् कुन् इत्यनुवर्तते। समीचीनं। तत्र व्याख्याता कथयति, सूत्रार्थं कथयति। धमा शब्दाग्निसंयोगयोः अस्मात् कुन् स्यात् धातोः धमादेशश्च इत्यर्थः इति तत्र उच्यते। तर्हि धमा इति धातोः कुन्, तस्य उ अवशिष्यते, अकादेशः धम, धातोः स्थाने धम इति आदेशः। तत्र अयम् आदेशः अनेकाल् अस्ति, अतः सर्वस्यापि स्थाने भवति। धमक इति रूपम् इति व्याख्याता कथयति, मूलेपि अस्ति। धमकः कर्मकारः, कर्म करोति यः सः कर्मकारः, अतः कर्म कर्तुः धमकः इति तत्र संज्ञान्तरम् अथवा नामान्तरं भवति। एवम् अग्रे सूत्रं दृश्यते मूले व्याख्यायाञ्च हनो वध च इति। तत्र हनः इति पञ्चम्यन्तं, वध इति लुप्तप्रथमाकं, विधीयमानं च इति अव्ययं। कुन् शिल्पि इत्यादि सूत्रात् कुन् इत्यनुवर्तते। हन् कुन् हन् वु हन् अक प्रकृतसूत्रेण वधादेशः। हनकः वधकः इति सिद्ध्यति। व्याख्याता कथयति पदगिरि हनहिंसागत्योः कुनि धातोर्वधादेशे च रूपं किम् वधक इति रूपम् इति भावः। सम्यक् इति। ततः अग्रिमं सूत्रं पठामः। बहुलमन्यत्रापि इत्यस्ति। तत्र बहुलम् इति प्रथमान्तं भवति, अन्यत्र इति अव्ययं भवति, अपि इति अपि अव्ययमेव भवति। कुन् शिल्पि इत्यादि सूत्रात् कुन् इत्यनुवर्तते। व्याख्याता कथयति अन्यधातोरपि कुन् स्यात् इति। कथयति कुह कुनि कुहग इति रूपं मूले कुह विस्मापने इति धातुः अस्ति खलु, अतः तस्मात् कुनि सति कुहकः इति रूपं भवति। तत्र कुहकः नाम तदेव यः विस्मापयति। ऐन्द्रजालिकाः विस्मापयन्ति खलु, तादृशीं क्रियां दर्शयन्ति यत् यस्याः सम्भवः न भवति। कस्यचित् शिरः कर्तयित्वा पृथक् कुर्वन्ति, पुनः योजयन्ति, सः कुहकः इति। अग्रे कथयति कृतकमिति, मूले कृतकम् इत्युक्तं खलु, कथयति कृतिछेदने
सम्यक्। तर्हि प्रकृते कृतधातोः कुनि सति कृतकम् अकादेशादिकं कृत्वा कृतकम् एवं प्रयोगम् अनुरुन्ध्य अन्यत्र अपि अस्माभिः अयं कुन् कर्तुं शक्यः इति भावः। समीचीनम्। ततः अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। कृषेर्वृद्धिश्चोदीचाम् इत्यस्ति। तत्र कृषेः इति पञ्चम्यन्तं भवति, वृद्धिः इति प्रथमान्तं भवति, च इति अव्ययपदं भवति, उदीचाम् इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः बहुवचनान्तं भवति। सम्यक्। तत्र कुन् शिल्पिसंज्ञयोः इत्यादि सूत्रात् कुन् इति अनुवर्तते। सम्यक्। ततः सूत्रार्थं पश्यामः। व्याख्याता कथयति कृषविलेखने अस्मात् कुन् उदीचां मते वृद्धिश्च इत्यर्थः। उदीचां ग्रहणात् वृद्धिविकल्पोऽयं वृद्धिविधिः इति। कार्षकः कृषक इति रूपं। सम्यक्। कृषधातोः कुनि सति तदेव कृषिं यः करोति सः कार्षकः इत्यपि भवति, कृषकः इत्यपि भवति। तर्हि वृद्धिविकल्पः खलु। उदीचां मते वृद्धिः, अन्येषां मते न। अतः यत्र वृद्धिः भवति तत्र कुनि किति परतः अपि वृद्धिः अत्र भवति विधानसामर्थ्यात्। अतः वृद्धिपक्षे कार्षकः, तदभावे तु कृषक इत्येव। सम्यक् इति अयं विशेषः अत्र भवति। अग्रे सूत्रं भवति उदकञ्च इति। तत्र उदकम् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। व्याख्याता कथयति उन्दीक्लेदने अस्मात् कुन्। सम्यक्। मूले उदाहरणं दत्तं खलु। उदाहरणम् इदं सूत्रे एव उदाहरणं भवति उदकम् इति। उदकमेव उदाहरणमिति। व्याख्याता कथयति ननु कुन् शिल्पिसंज्ञयोः इत्यादिना संज्ञात्वात् सिद्धम् इत्यतः प्रपञ्चार्थमिति। प्रपञ्चार्थमेव इदं वर्तते, यद्यपि पूर्वेणैव सिद्धं, नाम कुन् शिल्पि इत्यादिना एव सिद्धम् इति भावः। सम्यक्। तर्हि कुन् उन्द् व न लोपः भवति अनिदितां हरोदहायाः इति इत्यनेन। अतः उदक इति सिद्ध्यति। अग्रिमं सूत्रं पश्यामः। वृश्चिकृष्योः किकन् इत्यस्ति। सम्यक्। तत्र वृश्चिकृष्योः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। पञ्चम्यर्थे अत्र षष्ठी वर्तते। वृश्चिश्च कृषिश्च वृश्चिकृषीतयोः वृश्चिकृष्योः किकन् इति विधीयमानं प्रथमान्तं भवति। ततः किकन् इति प्रथमान्तं भवति। व्याख्याता कथयति ओवृश्चुच्छेदनेन वृश्चिति इका निर्दिष्टः धातुः यः सूत्रे वर्तते सः कः। ओवृश्चुच्छेदने कृषविलेखने आभ्यां किकन् स्यात्। एवं खलु। वृश्चिक इति रूपम्। एवं खलु। तर्हि वृश्च किकन्, किकनः किम् अवशिष्यते? इक इत्येव खलु। मूले तु साक्षात् उदाहरणद्वयं दत्वा विषयः समापितः। वृश्चिक इत्यत्र इक इति श्रूयते खलु। अतः किकनी ककारस्यापि तु संज्ञाद्यस्य नकारस्य अन्त्यस्य च इक इति अवशिष्यते। तर्हि व्रश्च इक प्रकृते सम्प्रसारणम्। एवं खलु। अतः तदेव ग्रहिज्या वैवदि वष्टि इत्यादि सूत्रेण सम्प्रसारणाच्च पूर्वरूपं वृश्च इक वृश्चिक
विभक्तिकार्ये कृते वृश्चिकः इति रूपं सिद्धं भवति। व्याख्याता कथयति किष्कुर्हस्ते वितस्तौ च शूककीटे च वृश्चिके इत्यमरः। ततः कृषिकः इति तत्र कृषधातोः किकिनी कित्वात् गुणः न भवति। कृषिका तदेव कृषकः यस्मिन् अर्थे साधितः पूर्वं तस्मिन् अर्थे अयमपि प्रयोगः भवति। व्याख्याता कथयति क्षेत्राजीवः कर्षकश्च कृषिकश्च कृषीवलः इत्यमरः। कृषीवलः इति तु अष्टाध्यायीसूत्रद्वारा सिद्ध्यति। सम्यक् इति अयं विशेषः अस्मिन् सूत्रे। अग्रे सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते प्राङ्पणिकषः इत्यस्ति। तत्र प्राणि सप्तमी विभक्तेः एकवचनान्तं भवति, पणिकषः इति पंचमी विभक्तेः एकवचनान्तं भवति। प्रश्च आञ्च प्राङ् तस्मिन् प्राङि समाहारद्वन्द्वः भवति। पणिश्च कषच पणिकष् तस्मात् पणिकषः इत्यत्रापि समाहारद्वन्द्व एव भवति। वृश्चिकृश्चयोः इत्यादि सूत्रात् किकन् इत्यनुवर्तते। व्याख्याता कथयति सूत्रार्थं प्राङि उपपदे पणव्यवहारे स्तुतौ च कषहिंसायाम् इति धातुभ्यां नाम पणधातोः कषधातोः च किकन् स्यात् इत्यर्थः। सम्यक्। तर्हि तत्र प्राङि अर्थात् समुदायद्वयम् अत्र विवक्षितं वर्तते। प्रापणिक इति कथयति प्र आङ् पूर्वकपणधातोः रूपम्। सम्यक्। तर्हि तत्र प्रापणिक इत्येतस्य नाम तदेव यः वणिक्वृत्तिं करोति सः वणिग्वृत्तिं करोति। अस्तु। प्राकषिक इति कथयति कषधातोः रूपम्। आम् तर्हि पणधातोः किकनि प्रापणिक इति सिद्धं। यदा इक इति अवशिष्यते कषधातोः नाम प्र आङ् इति द्वयपूर्वकात् कषधातोः प्राकषिक इति च रूपं तत्र भवति। अग्रे तत्र मूले कथयति अर्थं पश्यन्तु प्रापणिकः पण्यविक्रयी इति खलु तदेव वणिग्वृत्तिमान्। प्राकषिकः परदारोपजीवी नाम अन्यस्य पत्न्याः कारणात् यः जीवति जारादिः सः। सम्यक्। अस्तु। इदानीम् अग्रे अग्रिमं सूत्रं मूले व्याख्यायां च दृश्यते मुषेर्दीर्घश्च इत्यस्ति। तत्र मुषेः इति पञ्चम्यन्तं भवति, दीर्घः इति प्रथमान्तं, च इति च अव्ययपदं भवति। सम्यक्। तत्र उच्यते नाम प्रकृते तदेव वृश्चिकृष्योः इत्यस्मात् इत्यादितः किकन् इत्यनुवर्तते। व्याख्याता कथयति मुषस्तेये इत्यस्मात् किकन् स्यात् धातोर्दीर्घश्च। मूषिक इति रूपं मूले उक्तं मूषिक आखुः। तर्हि मुषधातुः तस्मात् किकन् मूष इक धातु तत्र उकारस्य दीर्घश्च मूषिक। व्याख्याता कथयति उन्दुरुर्मूषिकोऽप्याखु। मूषिकोऽप्या तत्र अवग्रहद्वयस्य अपेक्षा प्रायः नास्ति। मूषिकः अपि एकः अवग्रहः युज्यते, द्वयस्य अपेक्षा नास्ति। भवतां व्याख्यायां नास्ति चेत् क्लेशो नास्ति। आखुः आखु इत्यमरः अमरे एवमुच्यते। आखुः इत्यत्र वस्तुतः विसर्गः अपेक्षितः अथवा समाहारः विवक्षितः स्यात्। अस्तु एवं खलु।
अग्रे स्यमे सम्प्रसारणञ्च इत्यस्ति। स्यमेः इति पञ्चम्यन्तं पदं भवति। इका निर्दिष्टः वर्तते अत्र धातुः। सम्प्रसारणम् इति प्रथमान्तं च इति च अव्ययपदं भवति। व्याख्याता कथयति। अत्र तदेव वृश्चिकृष्योः इत्यतः कुन् इत्यपि अनुवर्तते। व्याख्याता कथयति स्यमो शब्दे अस्मात् किकन् धातोः सम्प्रसारणं दीर्घश्चेत्यर्थः। धातोः सम्प्रसारणमपि भवति, दीर्घोऽपि भवति। तर्हि स्यं किकन् स्यम् इक धातोः सम्प्रसारणं स इ अ म इक सम्प्रसारणस्य पूर्वरूपं दीर्घः च सीम इक सीमिक इति रूपम्। व्याख्याता कथयति चाद्दीर्घः नाम गतसूत्रः दीर्घः इत्यपि स्वीक्रियते। सीमिकः वृक्षभेदः इति मूले कथयति। नाम कश्चन वृक्षः वर्तते, तस्य वृक्षविशेषस्य नाम इदं भवति। ततः अग्रिमं सूत्रं पठामः। क्रिय इकन् इति। क्रियः इति पञ्चमी विभक्तेः एकवचनम् इकन् इति प्रथमान्तं भवति। अधुना किकनः प्रसङ्गः सम्पन्नः, इकनः आरब्धः। व्याख्याता कथयति डुक्रीयद्रव्यविनिमये इत्यस्मात् इकन् प्रत्ययः इत्यर्थः। क्री इक ततश्च गुणः भवति। क्रे इक अयादेशे क्रय इक क्रयिक इति भवति। तत्र व्याख्याता कथयति गुणे अयादेशे च रूपं मूले उक्तं क्रयिकः क्रेता। नाम क्रेतुः कृते उपयुज्यमानः शब्दविशेषः अयं क्रेता। सम्यक्। ततः अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति आङि पणिपनि मूले पश्यामश्चेत् आङि पणिपनिपतिखनिभ्यः इति। आङि इति सप्तम्यन्तं भवति, पणिपनिपतिखनिभ्यः इति पञ्चम्यन्तं भवति। पण्यादीनाम् अत्र इतरेतरयोगद्वन्द्वः भवति। तद् व्याख्याता कथयन्नस्ति। गतसूत्रात् नाम क्रिय इकन् इत्यतः इकन् इत्यनुवर्तते। व्याख्याता कथयति पणौ व्यवहारे स्तुतौ च पन च नाम पन इत्यपि धातुः अस्ति। पणि पनि सूत्रे विपरीताकारः पत्लगतौ खनु अवधारणे येषां द्वन्द्वात् पञ्चमी भवति इत्युच्यते। सम्यक्। पनधातुः अपि व्यवहारे स्तुत्यर्थकश्च पण इति तु अस्ति एव। सम्यक्। द्वन्द्वात् पञ्चमी इत्युक्तं व्याख्याता अग्रे उच्यते आङि उपपदे तेभ्यः इकन् प्रत्ययः स्यात्। आङि उपपदे अनेन इकनारूपसिद्धेः प्राङि पणिकष इत्यत्र पणिग्रहणं प्रपञ्चार्थम्। एवम् अनेन इकनैव सिद्ध्यति खलु। अतः पणिकष इत्यत्र पणिकष इति प्राङि पणिकषः इत्यत्र एवमेव नाम तत्र पणि प्रपञ्चार्थं वर्तते। यतः अनेनैव खलु सिद्ध्यति इति कथयति। उपसर्गान्तरनिवृत्त्यर्थं वा तत् नाम अन्यः उपसर्गः तत्र नागच्छेत् तदर्थं तत् सूत्रं वक्तव्यम् इति भावः। सम्यक्। अस्तु, प्रकृते क्रमशः उदाहरणानि पश्यामः। किं कथयति आपणिकः एवं खलु। तर्हि प्रकृते उपसर्गपूर्वकात् पणधातोः इकनि आपणिकः इति प्रयोगः सिद्धः भवति। तदेव वणिक्कर्म करोति यः सः क्रयणादिकं विक्रयणादिकं करोति यः सः आपणिकः। अग्रे आपनिकः इन्द्रनीलः किरातश्च इति एते अर्थाः भवन्ति। आपनिकः नाम
णत्वभेदकारणात् अर्थान्तरं गच्छति। यद्यपि धातोः अर्थः समानः परन्तु अर्थभेदो भवति धातूनाम् अनेकार्थत्वात्। समीचीनं। ततः पतधातुः अपि पठितः खलु, पाणिपनि पति। आपतिकः श्येनो दैवायत्तश्च इति कथयति। श्येनः नाम तदेव बृहदाकारकः पक्षिविशेषः। दैवायत्तश्च इति, दैवायत्तः नाम भाग्याधीनः, आपतिकः इत्युच्यते तदेव। अन्तिमः धातुः खन् धातुः, तत्र उच्यते आखनिकः। आखनिकः मूषिकः वराहश्च। मूषिकस्य अपि नामान्तरमिदं भवति, वराहस्यापि नामान्तरं भवति इति। सम्यक् अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते श्यास्त्याह्रियविभ्य इनच् इति। तत्र श्यास्त्याह्रियविभ्यः इति पञ्चमी बहुवचनान्तं भवति, इनच् इति प्रथमान्तं भवति। इनच् प्रत्ययप्रसङ्गः अधुना आरब्धः। श्यादीनाम् इतरेतरयोगद्वन्द्वः भवति, तान् अर्थसहितान् धातून् व्याख्याता अस्ति पठन्। कथयति श्यैं गतौ ष्ट्यै शब्दसङ्घातयोः ह्रियहरणे अवरक्षणादौ चत्वारः सन्ति यते खलु। एभ्यः इनच् स्यात् इति सूत्रस्य अर्थः। प्रथमम् उदाहरणं श्येनः इति। श्यै इति धातोः इनच् एवं किल। तर्हि श्यै इति धातोः इनचि सति श्यै इत्यत्र ऐकारः अस्ति खलु, तस्य ऐकारस्य आत्वम् आदे च उपदेशेषु इति श्या इन गुणः श्येन विभक्तिकार्ये श्येनः इति सिद्ध्यति, पक्षिविशेषः। ततः व्याख्याता कथयति पत्री श्येन उलूकस्तु वायसारातिपेचकौ इत्यमरः। अग्रे स्त्येनः, स्त्यै शब्दसङ्घातयोः इति धातुः खलु पठितः। ष्ट्यै इति वस्तुतः धात्वादेशः सः, तेन सत्त्वे सति निमित्तापाय नैमित्तिकस्याप्यपायः इति न्यायेन टकारो विगच्छति, स्त्यै इति आयाति। स्त्यै इनच्, स्त्यै इन, ततः आदेच उपदेशेषु इति भवति स्त्या इन गुणे सति स्त्येन। व्याख्याता कथयति स्त्येनश्चोरः। सम्यक्। सूत्रे अग्रिमः धातुः भवति ह्रियहरणे। हृ धातोः इनचि हृ इन गुणः हर् इन हरिण अणत्वम् अटुकुवाङ् इत्यनेन हरिण इति सिद्धं भवति। सम्यक्। ततः अग्रिमः धातुः भवति अव, अन्तिमश्च अवरक्षणादौ भवति खलु। हरिण इत्यत्र व्याख्याता कथयति मृगे कुरङ्गवातायुहरि वातायुहरिणाजिनयोनयः इत्यमरः। सम्यक्। अवधातोः इनचि अव इन अविन अविनोध्वर्युः, अध्वर्योः एषा संज्ञा भवति अविनः इति। सम्यक्। ततः अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते वृजेः किच्च इति। तत्र वृजेः इति पञ्चम्यन्तं भवति, कित् इति प्रथमान्तं, च इति अव्ययं, श्यास्त्या इत्यादिसूत्रात् इनच् इति अनुवर्तते। तत्र सूत्रार्थः व्याख्यात्रा उच्यते वृजीवर्जने अस्मात् इनच् स्यात् स च किद् भवति इत्यर्थः। तस्य कित्तं च आरोप्यते। सम्यक्। ततः वृज् इन ऋवर्णस्य
गुणः न भवति कित्वातिदेशकारणात्। अतः वृज् इन वृजिन विभक्तिकार्ये कृते वृजिनम् इति सिद्ध्यति। वृजिनम् इति व्याख्याता कथयति कलुषं वृजिनैनौघमंहो दुरितदुष्कृतम् इत्यमरः। सम्यक्। पापादयः अर्थाः भवन्ति। वृजिनम् अर्थः पापम्। अग्रे अपि कथयति वृजिनं कल्मषे क्लीबम् इति मेदिनी इति। सम्यक्। अग्रिमं सूत्रं भवति मूले व्याख्यानं च अजेरजच। अजेः इति पञ्चम्यन्तं भवति। अजः अजः अज इति लुप्तप्रथमाकं भवति विधिमानं। च इति अव्ययपदं भवति। श्यास्त्या इति सूत्रात् इनच् इति अनुवर्तते। व्याख्याता कथयति अजगतिक्षेपणयोः अस्मात् इनच् अजेरजादेशश्च इत्यर्थः। न च अजेः अजादेशविधानं व्यर्थमिति वाच्यं विभावबाधनार्थं तदावश्यकत्वात्। अजेः अज इत्येवादेशः कुतः इति चेत् अजेर्व्यघञपोः इति अस्माभिः पठितं यत् सूत्रं पूर्वं, तस्मात् वि इति आदेशः न प्राप्नुयात् तदर्थम् अजेः अजादेशः अत्र उच्यते इति भावः। उदाहरणम् अजिनं। तर्हि अज इन। सम्यक्। अजिन इति भवति। अजिनं विभक्तिकार्ये कृते अजिनं भवति। व्याख्याता कथयति अजिनं चर्मकृत्तिः स्त्री इत्यमरः। मृगचर्मणः कृते अपि उच्यते अजिनं चर्म इत्यपि अर्थः भवति। सम्यक्। अग्रिमं सूत्रं भवति बहुलमन्यत्रापि इति। सम्यक्। तत्र 95-तमं सूत्रमपि आसीत् बहुलमन्यत्रापि। अत्रापि वर्तते बहुलमन्यत्रापि, परन्तु स्थानभेदात् अर्थभेदः भवति। अस्तु, तर्हि बहुलम् इति प्रथमान्तम्, अन्यत्र इति अव्ययं च इत्यपि अव्ययं। व्याख्याता कथयति नाम तदेव इनच्चः प्रसङ्गः वर्तते। व्याख्याता कथयति अन्येभ्योऽपि धातुभ्यः इनज् वक्तव्य इत्यर्थः। सम्यक्। तर्हि तत्र प्रयोगाः साध्यन्ते। मूले पश्यन्तु कठिनं। व्याख्याता कथयति कठकृच्छ्रजीवने इत्यस्मात् रूपं कठिनं। मूले अग्रिमं रूपम् अस्ति नलिनं। तत्र कथयति नलिनमिति नलगहने तस्माद् रूपम् इति। सम्यक्। तत्र कमलस्य नामान्तरं भवति। मलिनम् इत्यस्ति खलु, कथयति मलधारणे इत्यस्माद् रूपं। मूले अस्ति कुण्डिनं कुडिदाहे इत्यस्माद् रूपं। तत्र इदित्वान्नं भवति। द्यतेरिति मूले उक्तं द्यतेः यत् परुषि दिनं दिवसोऽपि दिनं। नाम दो अवखण्ड। व्याख्याता कथयति दो अवखण्डने नाम ष्टिपा निर्दिष्टः वर्तते। मूले द्यतेः इत्युक्त्वा दो अवखण्डने इत्यस्मात् इनचः स्यादिति। इनचः इति न वक्तव्यम्। इनच् इति तत्र चकारः हल् रूपः इति चिन्तयामि। इनच् स्यादित्यर्थः। रूपं किं? दिनम् इति रूपं। यत् परुषि दिनं दिवसोऽपि दिनं नाम एतत् अर्थाः उच्यमानाः वर्तन्ते खलु। तत्र दिवसार्थेपि उच्यते, परुषार्थे अपि दिनशब्दः उच्यते। परुषम् अर्थात् खण्डितं। तर्हि दो धातोः इनच् आत्वं भवति। दा इन ततः आकारस्य लोपः। एवं खलु। आतो लोपे इति च इति वा? तथा चेत् तस्य निमित्तानि अपेक्षितानि। निमित्तानि यदि न सन्ति तर्हि बहुलकत्वात् बहुलम् अतएव बहुलम् इत्युक्तं खलु। बाहुलकात् प्रकृते आलोपः ज्ञेयः। द इन दिन विभक्तिकार्ये कृते दिनम् इति रूपं सिद्धं भवति। अग्रे सूत्रं भवति द्रुदक्षिभ्यामिनन् इति।
दुद्रक्षिभ्याम् इति पञ्चम्यन्तं भवति। इनन् इति तत्र प्रथमान्तं भवति। दृश्च दक्षिश्च दृद्रक्षी ताभ्यां दृद्रक्षिभ्याम् इतरेतरयोगद्वन्द्वः भवति। व्याख्याता कथयति दृगतौ दक्षवृद्धौ आभ्याम् इनन् स्यादित्यर्थः। सम्यक्। तर्हि तत्र उदाहरणं वर्तते। एकं तु द्रविणं, द्रुधातोः इदम् उदाहरणं। द्रु इनन्, इननः इन अवशिष्यते। द्रु इन धातोः गुणः अवादेशः। द्रव इन द्रविण अणत्वे च सति द्रविणम् इति सिद्ध्यति। द्रविण इति सिद्ध्यति विभक्तिकार्ये द्रविणम् इति। दक्षधातोः इनचि दक्षिणः दक्षिणा इति रूपद्वयं भवति। व्याख्याता कथयति हिरण्यं द्रविणं द्युम्नम् इत्यमरः। दक्षिण इति दक्षिणे सरलोदारौ, सरलः उदारः, सुकलः दातृभोक्तरि इत्यमरः। नाम दक्षिणशब्दस्य एते अर्थाः भवन्ति। दक्षिणा इति तत्र दक्षिणशब्दापेक्षया ईषत् भिन्नार्थत्वं भजते। कस्यचित् कृते श्रद्धया धनादिदानम्। अस्तु, अग्रिमं रूपं पश्यामः। अर्तेः किदिच्छा इत्यस्ति अग्रिमं सूत्रम्। अर्तेः इति पञ्चम्यन्तं भवति। कित् इति प्रथमान्तं भवति। इत् इत्यपि प्रथमान्तं भवति। च इति तु अव्ययं भवति। सम्यक्। तत्र प्रकृते दुद्रक्षिभ्याम् इननित्यतः इननित्यनो वर्तते। सूत्रस्य अर्थं व्याख्याता कथयति ऋगतौ अस्माद् इनन् स च कित् धातोः इत्त्वं चादेशः। सम्यक्। रपरत्वम् इरिणं शून्यं। तर्हि कथं प्रक्रिया? ऋ धातोः इनन् ऋ इन तस्य कित्वं वर्तते। अतः प्रकृते गुणः न भवति। अपि च धातोः इदादेशः अपि भवति। इत् च इति उक्तं खलु। अर्तेः कित् इत् च। तर्हि इ स च इदादेशः रपरसन् भवति। इर् इन इरिन विभक्तिकार्ये इरिनम् अणत्वम् अपि भवति। इरिणम् इति भवति। व्याख्याता इरिणं शून्यम् ऊषरम् इत्यमरः इति खलु। शून्यम् इति अर्थः भवति। ऊषरम् इति अपि अस्य अर्थः भवति। अग्रे सूत्रम्। वेपितुह्योर्ह्रस्वश्च इति। वेपितुह्योः इति षष्ठी भवति। पञ्चम्यर्थे षष्ठी भवति। ह्रस्वः इति प्रथमान्तं च इति अव्ययं। वेपिश्च तुहिश्च वेपितुही तयोः वेपितुह्योः। सम्यक्। ह्रस्वः इति प्रथमान्तं च इति अव्ययं च भवति। सम्यक्। व्याख्याता कथयति अत्र तदेव द्रुदक्षि इत्यादि सूत्रात् इननित्यमेव वर्तते। व्याख्याता कथयति टु वेपृकम्पने तुहिर अर्दने। एवं खलु। वेपि इत्यस्मात् टु वेपरि तुहि इति तुहिर अर्दने। आभ्याम् इनन् धातोः ह्रस्वश्च इत्यर्थः। इनन् इति प्रत्ययः भवति। धातोः ह्रस्वः च भवति। सम्यक्। तर्हि एकारस्य ह्रस्वः इकारः कथं? व्याख्याता कथयति कथं तदस्ति खलु। एच इह्रस्वादेशे इति परिभाषाकारणात्। सम्यक्। रूपद्वयं मूले दृश्यते। वेप्रि इत्येतस्य विपिनं तुः इत्यस्य तुहिनं। तर्हि वेपधातोः इननि वे धातोः ह्रस्वः अपि भवति। एकारस्य इकारः भवति। विप् इन विपिन विभक्तिकार्ये कृते विपिनं। तुः धातोः तुहिनं। सम्यक्।
तुः इत्यत्र तु आदावेव ह्रस्वः वर्तते। पुनः ह्रस्वविधानसामर्थ्यात् गुणः न भवति, लघुपदगुणः न भवति इति तत्र द्रष्टव्यं। व्याख्याता कथयति अटव्यरण्यं विपिनम् इत्यमरः। अस्तु, तुहिनमिति लघुपदगुणे ह्रस्वः एवम्। अस्तु, लघुपदगुणः वा भवतु, नाम आदौ गुणः भवति चेत् तस्य पुनः एतेन ह्रस्वः भविष्यति, अथवा ह्रस्वविधानसामर्थ्यात् लघुपदगुण एव न इत्यपि प्रकारान्तरेण व्याख्यातुं शक्यम्। सम्यक्। अग्रे सूत्रं भवति मूले व्याख्यायां च तलिलुपिभ्यां च। सम्यक्। तत्र दृद्रक्षित् इत्यतः इननित्यनु वर्तते। तलिलुपिभ्याम् इति पञ्चमी द्विवचनान्तं वर्तते। तलिश्च लुपिश्च, तलिश्च पुलिश्च, तलिपुली। सूत्रं किमस्ति? तलिपुलिभ्यां च। तर्हि ताभ्यां तलिपुलिभ्यां व्याख्याता कथयति तलप्रतिष्ठायां पुलमहत्वे आभ्याम् इनन् स्यात्। मूले तलिनम् इति रूपं दत्तं, पुलिनम् इत्यपि अस्ति। मूले कोशवाक्यमपि उक्तमस्ति। तत्र व्याख्याता कथयति तलिनशब्दार्थं विवृण्णाः तलिनं विरले स्तोके इति। मूले पश्यन्तु, तलिनं विरले स्तोके स्वच्छेऽपि तलिनन्त्रिषु इति तत्र उच्यते। तलधातोः इननि तलिन इति भवति। पुलधातोः पुलिनं, तत्र व्याख्याता कोशं प्रस्तौति तोयोत्थितं तत्पुलिनं सैकतं सिकतामयम् इत्यमरः। सम्यक्। तदेव तटस्य सविधे जलेन यद् उत्थितं भवति, यद् आगतं भवति, यत्किमपि तत् पुलिनम् इत्युच्यते, अथवा तटः इत्यपि अर्थः भवति। सम्यक्। अग्रिमं सूत्रं भवति गर्वे रत उच्च इति। सम्यक्। तत्र गर्वेः इति पञ्चम्यन्तं भवति, अतः इति षष्ठ्यन्तं भवति, उत् इति प्रथमान्तं भवति। तत्र वेपि तुह्यो इत्यतः ह्रस्वः इत्यनुवर्तते। दुद्रक्षिभ्याम् इनन् इत्यतः इनन् इत्यनुवर्तते। व्याख्याता कथयति ह्रस्वः इत्यस्य अपेक्षा अस्ति वा न वा इति पश्यामः। व्याख्याता कथयति गर्वमोचने अस्मात् इनन्। सम्यक्। अकारस्य उकारः आदेशः इत्यर्थः, तावदेव। अतः ह्रस्वानुवृत्तिः नापेक्षिता। व्याख्याता कथयति स्त्रीत्वविवक्षायाम् आह गौरादित्वादिति। मूले गुर्विणी धातुः कः? गर्व प्रत्ययः कः? इनन्, गर्व इन। सम्यक्। अनेनैव सूत्रेण, नाम गर्वेरत उच्च इति धातोः अकारस्य उदादेशः गुर्व इन, गुर्विना इति अकारान्तशब्दः सिद्धः भवति। पक्षे तु गुर्विणी इति भवति। गर्वमोचने इति अस्ति। कोऽर्थः? गर्भिणी इति मूले उक्तं खलु, गुर्विणी गर्भिणी। सम्यक्। तर्हि तत्र व्याख्याता कथयति किं? गुर्विणी इति नाम तद् स्त्रीत्वविवक्षायां तत्र षिद्गौरादिभ्यः भवति। व्याख्याता कथयति गुर्विणी इति आपन्नसत्त्वा स्याद् गुर्विणी, स्याद् गुर्विण्यन्तर्वर्त्नी च अन्तर्वर्त्नी च गर्भिणी इत्यमरः इति अमरे नामान्तरमपि वर्तते। सम्यक्। ततः अग्रे पश्यामः। आम्, अग्रिमं सूत्रं भवति मूले व्याख्यायां च रुहेश्च। रुहेः इति पञ्चम्यन्तं च इति अव्ययपदं दुदृक्षिभ्याम् इनन् इत्यतः इनन् इत्यनुवर्तते।
व्याख्याता कथयति रुह बीजजन्मनि प्रादुर्भावे च अस्मात् इनन् प्रत्ययः इत्यर्थः। उदाह्रियते रोहिणः, तर्हि रुह इन लघुपदगुणः, रोहिणत्वं रोहिणः। व्याख्याता कथयति उपधागुणे रूपं गौरादित्वात् रोहिणी नाम स्त्रीत्वविवक्षायां चेत् षिद्गौरादिभ्यश्च इत्यनेन ईषि सति रोहिणी इति भवति इति भावः। व्याख्याता कथयति अर्जुनी अज्ञा रोहिणी स्यात् इति वैश्यवर्गे अमरः। सम्यक् इति पर्यायशब्दः उक्तः। एवं खलु रोहिणः अर्थात् चन्दनवृक्षस्यापि नामान्तरं भवति, यस्य उत्पत्तिः जायते बीजोत्पत्तेः परं, सोऽपि रोहिणः इति उच्यते। अस्तु, अग्रे सूत्रं भवति महेरिणञ्च इति। महेः इति तत्र पञ्चम्यन्तं पदं भवति। इणन् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। चकारा तत्र इणन् अपि स्वीक्रियते। तद् व्याख्याता कथयन्नस्ति महपूजायाम् अस्मात् इणन् स्यात् चकाराद् इणन् अपि। सम्यक् अनुबन्धभेदकारणात् तदाश्रितकार्येषु अपि भेदः भवति लक्ष्ये। सम्यक् मूलेपि उक्तमेव चादिनन्। तत्र महिनं राज्यम् इत्युच्यते। कथयति माहिनमिति व्याख्याता इणणः णित्वात् उपधः वृद्धिः। तर्हि मह इणण मह इण उपधः वृद्धौ माह इण माहिन विभक्तिकार्ये कृते माहिनं। महिनमिति कथयति इणनि रूपम्। इणनि तु निमित्ताभावात् उपधः वृद्धिर्न भवति इति भावः, अतः महिनम् इत्येव भवति इति। सम्यक् इति अत्रत्यः कश्चन विशेषः। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति क्विब्वचि प्रच्छि। मूले पश्यामश्चेत् तत्र क्विब्वचि प्रच्छि श्रीसृपृ पुनः पठामि। क्विब्वचि प्रच्छि श्रीसूद्रुपृज्वां दीर्घो सम्प्रसारणं च इत्यस्ति। पदच्छेदं पश्यामः। क्विप् इति प्रथमान्तं भवति, एवं खलु। ततः वचि प्रच्छि श्रीसृदृपृज्वाम् इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः बहुवचनान्तं भवति। दीर्घः इति प्रथमान्तं भवति, असम्प्रसारणम् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। न सम्प्रसारणम् असम्प्रसारणम्। वच्यादीनां तु प्रकृते इतरेतरयोगद्वन्द्वः भवति, तत् व्याख्यातः कथयति। पश्यन्तु। वच परिभाषणे प्रच्छज्ञीप्सायां श्रियसेवायां सुगतौ दृङ्गतौ पृङ्गतौ जुगतौ सौत्रः भवति। येषां द्वन्द्वात् षष्ठी पञ्चम्यर्थकषष्ठी एषा इति। षष्ठी अपि स्वीकर्तुं शक्यते। पञ्चम्यर्थोपि अस्ति, षष्ठ्यर्थोपि यत्र वर्तते। यतः एतेषां दीर्घोऽपि भवति, सम्प्रसारणमपि भवति इत्यपि खलु उच्यमानं वर्तते खलु। अपि च एभ्यः क्विप् इति प्रत्ययः अपि भवति इति भावः। तदेव व्याख्याता कथयन्नस्ति एभ्यः क्विप् स्यात् दीर्घः कित्वात् प्राप्तसम्प्रसारणाभावश्च। ओहो, सम्प्रसारणमिति न असम्प्रसारणं। कित्वात् प्राप्तं यत् सम्प्रसारणं तच्च न भवति। तदेव कथयति कित्वात् प्राप्तसम्प्रसारणाभावश्च स्यादित्यर्थः इति। सम्यक् इति सूत्रस्य अर्थो भवति। ततः अत्र उदाहरणानि अधुना पश्यामः।
प्रथमम् उदाहरणं भवति वाक्। तर्हि प्रकृते धातुः कः अस्ति प्रथमः? वच् इति धातुः, तस्मात् क्विपः सर्वलोपः भवति। सम्यक्। अपि च दीर्घः प्रकृतसूत्रेण भवति वाक्, वाच् इति भवति। चोः कु इत्यनेन कुत्वे सति तत्र वाक् इति लभ्यते। सम्प्रसारणं प्राप्तं भवति, तस्य सम्प्रसारणस्यापि अत्र निवृत्तिः क्रियते, वाक् इत्येव भवति। अन्यथा सम्प्रसारणे सति तु उक् इति किमपि अनिष्टं भवति स्म इति भावः। व्याख्याता तदेव कथयति, क्विपः सर्वलोपितया कुत्वे नाम वेरप्रयुक्तस्य इत्यादिकं सर्वं कृत्वा कुत्वे नाम चोः कु दीर्घे अनेनैव सूत्रेण वचिष्वपि यजादीनामिति सम्प्रसारणाभावे च रूपम् इति। सम्यक् सम्यक्। वाणी इति अर्थः भवति। अग्रे रूपं भवति प्राट् इति। धातुः कः? प्रच्छ इति धातुः भवति। तत्र व्याख्याता कथयति प्रच्छधातोः क्विपि ग्रहिज्येति सम्प्रसारणाभावे दीर्घे प्राच्छ इति जायते खलु। छस्य छोषूडनुनासिके चेति शकारे प्राश्, वृश्चेति षत्वे प्राश्, जष्ट्वे झलाञ्जषन्ते प्राड्, चर्त्वे वावसाने प्राट् प्राड् इति रूपद्वयं भवति खलु। चर्त्वे च रूपम् एवं खलु। तर्हि विशिष्टः प्राट् प्राड् प्राशौ प्राशः इत्यादीनि रूपाणि अत्र भवन्ति। सम्यक्। इति विशिष्टः अयमपि कश्चन प्रयोगः, प्रच्छकः इति भावः। ततः अग्रे श्रीरिति धातुः कः अस्ति अग्रे? श्री, श्रियसेवायाम् इति खलु। व्याख्याता कथयति दीर्घे रूपं। धातुः पूर्वं व्याख्यात्रा परिचायित एव श्रियसेवायां। तर्हि श्री क्विप् सर्वलोपः, दीर्घश्च भवति श्री, सुप्रत्ययः विभक्तिकार्ये श्रीः इति भवति। कथयति कृदिकारादिति ङीष्तु न शङ्क्यः। कुतः? कृतः यः इकारः इति व्याख्यानात्। अत्र इकारस्य कृदवयवत्वं नास्ति, कृतप्रत्ययस्तु सर्वलुप्तः, तस्य सर्वात्मना लोपः भवति। अतः कृदिकारादक्तिनः इति नात्र भवति इति भावः। सम्यक्। कृदिकारादक्तिनः इति च अस्माभिः पूर्वं सुपठितमेव। ततः अग्रे स्रूः इति साधने व्याख्याता कथयति स्रुधातोः सुगतौ नैव स्रुगतौ। मूले व्याख्यात्रा किमुक्तं श्रियः सु इति, तन्न स्यात्, स्रु इति स्यात्। सम्यक्। तर्हि स्रुधातोः क्विपि सम्प्रसारणाद्यभावः अपि च दीर्घः भवति। सम्यक्। अतः प्रकृते स्रू विभक्तिकार्ये कृते स्रूः इति सिद्ध्यति। मूले कथयन् अस्ति एतत् शब्दविषये, स्रवत्यतः नाम अस्मात् स्रवति घृतादिकमिति स्रूः यज्ञोपकरणम् इति, येन घृताहुतयः प्रदीयन्ते किल तत्। सम्यक्। अग्रे भवति द्रुधातोः द्रुर्हिरण्यं। व्याख्याता कथयति द्रुधातोः रूपं द्रु, परन्तु मूले तत्र ह्रस्वः प्रयुक्तः दृश्यते, तथा न स्यात्। तत्र वस्तुतः दीर्घः कर्तव्यः, द्रू इति। द्रूर्हिरण्यम् इति वक्तव्यं, नाम धनम् इति अर्थः भवति इति भावः। द्रुङ्गतौ इति धातोः क्विपि इदं रूपम्। अग्रे प्रू अर्थात् पृङ्गतौ इति भवति खलु। तत्र व्याख्याता किमेव न उक्तं, कटप्रूः कामरूपी कीटश्च इति तत्र रूपम् अत्र उक्तं वर्तते। नाम कटं प्रवते इति विग्रहे कटपूर्वकात् प्रू धातोः क्विपि सति कटप्रू, तदेव प्रकृते क्विप् भवति, उकारस्य दीर्घः च भवति, कटप्रू इति जायते विभक्तिकार्ये कृते कटप्रूः। शब्दः अस्माभिः पूर्वं पठितः वर्तते, अष्टाध्याय्ये अपि साधितः वर्तते अयं शब्दः।
तत्र जु इति अन्तिमः धातुः जु गत्यर्थकः सौत्रः धातुः इत्युक्तं खलु तत्र कथयति जु शब्दार्थं विवृण्वन् मेदिनीकोशमाः तत्र जु धातोः क्विप् दीर्घः जू इति जूः इति जायते विभक्तिकार्ये तत्र मेदिनीकोशमाः जूराकाशे सरस्वत्याम् इति मूले जूराकाशे सरस्वत्यां पिशाच्या जवने स्त्रियाम् इति एतावन्तः अर्थाः नाम तत्र कोशे उक्ताः वर्तन्ते एवं खलु शीघ्रं यः गच्छति एवं सरस्वती इति अपि अर्थः भवति आकाशम् इत्यादयः अर्थाः भवन्ति अतः जूः इति च सिद्ध्यति सम्यक् एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च उणादिषु द्वितीयस्य पादस्य चतुर्थ एष पाठः अस्माकं क्रमे सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः